घनपाठिनः ऋग्वेदस्य घनपाठं कुर्वन्ति भवन्तः जानन्ति। वेदपण्डितः अस्ति। संस्कृतभारत्याः प्रान्त अध्यक्षरूपेण कार्यं कुर्वन्तः सन्ति। गत प्रायः 25 वर्षेभ्यः महोदयः अस्माकं कार्येन सह संलग्नः अस्ति। प्रायः 2003 तः महोदयः अस्माकं कार्येन सह सम्बद्धः अस्ति। संस्कृतप्रचारं यत्र कुत्रापि गच्छति संस्कृतप्रचारं करोति, संस्कृतेन सम्भाषणं करोति, संस्कृतं पाठयति इत्यादिकमपि। महोदयः अपि स्वयं संस्कृतसम्भाषणशिबिरं चालितवान्। सः विशेषः अस्ति। पार्श्वे अस्ति श्री उमेश त्रिवेदी महोदयः। वृत्तिरीत्या न्यायालये कार्यं कृतवान्। सः अपि प्रायः 99 तः संस्कृतकार्ये अस्ति। 99 मध्ये संस्कृतं पठितवान्। 2000 वर्षे महोदयः शिक्षकप्रशिक्षणवर्गं कृतवान्। आहत्य 25 वर्षाणि सः अपि संस्कृतकार्येण सह सम्बद्धः अस्ति। न्यायालये कार्यं कृत्वा विरमणं प्राप्तवान्। विरमण अनन्तरं सम्पूर्णसमयं संस्कृतभाषा प्रचारनिमित्तं ददाति। वस्तुतः स्वयं न्यायालये सः अपि LLB अपि कृतवान्, अड्वकेट् अपि कार्यं कर्तुं शक्नोति, समर्थः अस्ति। परन्तु न्यायवादकार्यं पार्श्वे स्थापयित्वा संस्कृतप्रचारमेव करोमि इति सः कार्ये अस्ति। इतोपि वदामः चेत् सः वानप्रस्थि संस्कृतप्रचारकः, वानप्रस्थिरूपेण, अर्थात् रिटैर्मेण्ट् अनन्तरं, निवृत्ति अनन्तरं सम्पूर्णसमयं संस्कृतकार्यार्थं सर्वत्र गच्छति। गृहे अपि नास्ति, संस्कृतभारती यत्र सूचयति तत्र गत्वा कार्यं करोति। स्वग्रामः नल्गोण्डा अस्ति, परन्तु संस्कृतभारत्याः सूचनानुसारं दिल्सुखनगरे एकत्र कार्यालयः अस्ति, तत्र स्थित्वा समग्र तेलङ्गानाप्रान्तं पर्यटति महोदयः। यत्र कुत्रापि नूतनस्थले तत्र गत्वा दिनत्रयं दिनचतुष्टयं स्थित्वा नूतनजनानां कृते शिबिरं चालयित्वा आगच्छति। तथा रिटैर्मेण्ट् अनन्तरं बहवः समयं वृथा कुर्वन्ति, यथा धनसम्पादने अपि केचन निमग्नाः भवन्ति। परन्तु वानप्रस्थिरूपेण संस्कृतसेवां, देशसेवां कर्तुम् अग्रे आगतः महोदयः। अहम् एतेषां परिचयः अस्ति। अहं गोपालकृष्णः अस्मि, प्रान्त सहकार्यदर्शी संस्कृतभारत्याः। अत्र केचन ज्येष्ठाः सन्ति, तेषामपि परिचयं कारयामि। श्री गिरिहरनाथ महोदयः अत्र आगच्छति। चिन्ता नास्ति, शिबिरकार्यदर्शी खलु। श्री गिरिहरनाथ महोदयः, सः अपि संस्कृत अध्यापकः, सर्वकार्ये गवर्नमेंट मध्ये संस्कृत अध्यापकः अस्ति। अत्र उपविष्टमहोदय। सः निवृत्ति अनन्तरं सः अपि सम्पूर्णसमयं संस्कृतभाषा प्रचारनिमित्तं ददाति। एवं महोदयः पत्रालये शिक्षणप्रमुखः इति दायित्वं करोति, दायित्वं निर्वहति। प्रवेश परिचय शिक्षा कोविद संस्कृतभारत्याः परीक्षाः सन्ति, तेषां परीक्षाणां सञ्चालनं, पाठ शिक्षकाणां द्वारा छात्राणां कृते पाठनम्, आन्लैन् पाठनम् इत्यादिकम्, आफ्लैन् पाठनं सर्वं, परीक्षापत्राणां निर्वहणं, परीक्षापत्राणां सज्जता सर्वमपि महोदयः पश्यति। पूर्वम् आन्ध्रप्रदेशेपि कार्यं कृत्वा आगतवान् महोदयः, तत्रापि सरलप्रमुखरूपेण। पूर्वम् अत्रापि आसीत्, कुकटपल्ली जिल्ला उपाध्यक्षरूपेण कार्यं कृतवान्। पुनः आन्ध्रप्रदेशं तत्र कार्यं कृत्वा पुनः अत्र आगतवान्, पुनः अत्र कार्यं कुर्वन् अस्ति। अस्माकं पृष्ठतः अस्ति, वीडियो कुर्वन् अस्ति, श्री आनन्दकुमार महोदयः। सः अपि सम्पूर्णसमयं संस्कृतभाषा प्रचारनिमित्तं ददाति। सः विदेशे साफ्ट्वेर् उद्योगं कृत्वा ततः विरमणं कृत्वा संस्कृतसेवां करोमि इति अत्र आगतवान्। तेलङ्गाना मध्ये सम्पूर्णसमयं संस्कृतभाषा प्रचारनिमित्तमेव महोदयः कुर्वन् अस्ति। एवम् अस्माकं कार्यगणः अस्ति, बहवः कार्यकर्तारः, सर्वं समयं संस्कृतसमयं
संस्कृतभारत्याः कार्ये भवन्ति। अत्रैव अस्ति श्री माणव महोदयः अस्माकं मेहदीपट्टण जिल्ला कार्यदर्शी अस्ति। मेहदीपट्टणं वदामः महादेवपट्टणं, मेहदीपट्टणं जिल्ला कार्यदर्शी अस्ति। अत्र अस्ति श्री चैतन्यकृष्णः, एषः दिल्सुखनगर जिल्ला कार्यदर्शी अस्ति। एवमेव श्री हरिकृष्णः अस्ति। हरिकृष्णः अस्माकं जिल्ला शिक्षणप्रमुखः दिल्सुखनगरम्। आंजनेयुलु महोदयः, श्री दुरिशेट्टी आंजनेयुलु महोदयः, सः कूकटपल्ली जिल्ला कार्यदर्शी अस्ति। श्रीमती नागवाणी भगिनी, सा प्रांत बालकेन्द्र प्रमुखा अस्ति, बालकेन्द्र प्रमुखा अस्ति। बालकेन्द्राणां बालानां कृते शिक्षणम् एवम् एते ज्येष्ठाः सर्वे सन्ति। इतोपि कार्यकर्तारः आगच्छन्ति, तेषां समयानुगुणं मध्ये मध्ये आगच्छन्ति गच्छन्ति। एवमेव इतोपि द्वौ आगतौ, श्री डॉक्टर ए वी नरसिंहराव महोदयः प्रान्तगण सदस्यः, श्री कुटुंबशास्त्री महोदयः दिल्सुखनगर जिल्ला संपर्क प्रमुखः अस्ति। एतौ द्वौ अपि सम्पूर्णसमयं संस्कृतभारत्याः प्रचारकार्यार्थं यच्छन्ति। परिचय अनन्तरं अस्तु।